श्रीशैलेशतया पात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये तृतीये साधनाध्याये चतुर्थः अंगपादः। तत्र द्वितीयम् अधिकरणं सत्यं खलु? द्वितीयम् अधिकरणं स्तुतिमात्राधिकरणम्। पुरुषार्थाधिकरणानन्तरिकम् इदं द्वितीयम् अधिकरणं स्तुतिमात्राधिकरणम्। इदमपि एकसूत्रात्मकम् अधिकरणम्। स्तुतिमात्रमुपादानात् इति चेत् न अपूर्वत्वात् भावशब्दाच्च इति। तदादौ पारायणम्। ओमित्येतदक्षरमुद्गीतमुपासीता स एव रसानां रसतमः परमः परार्थ्योऽष्टमो यदुद्गीतः। इत्येवं जातीयके किं कर्माङ्गाश्रयाणां दृष्टिविशेषाणां विधिः आस्थेयः उत उद्गीतादिस्तुतिमात्रम् इति संशयः। विधित्वे सिद्धे हि गोदोहनादिवद् भवति, विधित्वमेव न सम्भवति इति पूर्वः पक्षः। इयमेव जुहुयात् स्वर्गलोके स्वर्गलोकः आहवनीयः इतिवत् कर्माङ्गभूत उद्गीतादिसम्बन्धितया उपादानात् रसतमत्वादेः तत् स्तुतिमात्रत्वमेव न रसतमत्वादिदृष्टिविधिः। राद्धान्तस्तु जुह्वादिविधिवत् उद्गीतादिविधेः अत्र असन्निधानात् रसतमत्वादेः अप्राप्तत्वाच्च उपासीता इति विधिप्रत्ययेन च न स्तुतिमात्रं तत् दृष्टिविधिरेव। भावशब्दाच्च इति द्वितीयं सूत्रम्। इदं सूत्रद्वयात्मकं, द्वयोः अपि सूत्रयोः सहैव व्याख्यानम्। अतः सूत्रद्वयम् एकसूत्रवद् भाति। न स्तुतिमात्रं तत् दृष्टिविधिरेव। सूत्रद्वयं व्याख्यातं स्तुतिमात्रमुपादानादिजेन्न अपूर्वत्वात्। भावशब्दाच्च
अत्र हाँ, स एष रसानां रसतमः इत्येवं रूपेण कर्मांग उद्गीतविद्यायाम् एकं वाक्यं श्रूयते। रसानां रसतमत्वेन रूपेण परमः परार्थ्यः अष्टमो यदुद्गीतः, परमः परार्थ्यः अत्यन्तं श्रेष्ठः, अर्थः नाम प्रयोजनम्, अर्थम् अनुगृह्णाति इति अर्थ्यम्, परार्थ्यः अयम् इति चेत् अत्यन्तं श्रेष्ठम् उत्कृष्टं च अर्थं प्रयोजनम् अनुगृह्णाति। श्रेष्ठः परमप्रयोजन अनुग्राहकश्च अयं कः? उद्गीतः, उद्गीतोपासनं। नादसहित त्रिमात्रात्मकस्य अस्य प्रणवस्य उपासनम् इत्यर्थः। प्रणवोपासनं परमानुग्राहकम्। एषः प्रणवः उद्गीतः रसानां रसतमः इति च उपपाद्य परमपुरुषार्थ अनुग्राहकम् इत्येवं रूपेण च उपपादयति तत्र श्रुतिः। अत्र अयम् उद्गीतः रसानां रसतमः इत्येवं रूपेण रसानां रसतमः इति चेत् श्रेष्ठः रसः, श्रेष्ठः रसः परमः रसः, अतः एव परमपुरुषार्थ अनुग्राहकः। रसानां रसतमत्वेन रूपेण तस्य उद्गीतस्य अनुसन्धानं कर्तव्यम् इत्येवं रूपेण ज्ञायते। इदानीम् इदं रसानां रसतमत्वेन रूपेण उद्गीतस्य यत् उपपादनं वर्तते तत् उद्गीतस्य स्तुतिरूपेण भवति अथवा उद्गीतस्य अनुसन्धानार्थं एषा दृष्टिविधिः इति। नाम उद्गीतं रसतमत्वदृष्ट्या अनुसन्धेयम् इत्यर्थः। रसतम स एष रसानां रसतमः इति रसतमत्वदृष्ट्या तस्य अनुसन्धानं कर्तव्यम्। नाम रसतमत्वदृष्टेः दृष्ट्या अनुसन्धानार्थं श्रुतिः विधानं करोति इति दृष्टिविधिः अयम् इत्यपि ज्ञायते। अतः इदम् अत्र दृष्टिविधानरूपम् अथवा स्तुतिरूपम् इति संशयः। उद्गीतस्य स्तुतिरपि रसानां रसतमत्वेन रूपेण कर्तुं शक्यते। नाम अर्थवादवाक्यम् अथवा दृष्टिविधानं, यथा आदित्ये ब्रह्मदृष्टिः तथा रसे उद्गीतदृष्टिः इत्यपि भवितुमर्हति। यतः दृष्टिविधिः अपि भवितुमर्हति इति दृष्ट्या अत्र सन्देहः।
रसतमत्वादि दृष्टिविधिपरत्वमेव इति सिद्धान्तः। एवं रसानां रसतमत्वेन रूपेण तत्र स्तुतिमात्रपरत्वम् इति पूर्वः पक्षः। तदेव अत्र आदौ दर्शयति। ओम इत्येतदक्षरमुद्गीतमुपासीत, प्रणवस्य उद्गीतस्य उपासनं, तमक्षरमेव उपासीत, उद्गीतमिति उपासीत, उद्गानरूपेण सार्धत्रिमात्रक रूपेण तस्य उपासनं कुर्वीत। यतोहि सः प्रणवः उद्गीतः एव रसानां रसतमः, परमः परार्थ्योऽष्टमो यदुद्गीतः इति अस्य माहात्म्यम् उपवर्णयति। तत्र कर्मांगाश्रयाणां दृष्टिविशेषाणां विधिरास्थेयः उत उद्गीतस्तुतिमात्रम् इति संशयः। अत्र उद्गीतस्य केवलम् अर्थवादवचनं स्तुतिमात्रं क्रियते, अथवा उद्गीतस्य इदं तु कर्माङ्गं, कर्माङ्गत्वेन रूपेण विद्यमान उद्गीतविद्या, तदाश्रयत्वेन रूपेण उद्गीतस्य अंगरूपेण उद्गीतस्य उपासनसन्दर्भे दृष्टिविधानं विधीयते। रसानां रसतमत्वेन रूपेण अनुसन्धानमिति। अतः दृष्टिविधानरूपमिदं कर्माङ्गाश्रयणे इति संशयः। दृष्टिविशेषाणां इदं यद् कर्माङ्गाश्रयाणां दृष्टिविशेषाणां विधिः इति पूर्वः पक्षः सिद्धान्तः, उद्गीतादिस्तुतिमात्रम् इत्येवं रूपेण पूर्वः पक्षः। कुतः अस्य विधित्वं न सम्भवति? कुतः विधित्वं न सम्भवति? गोदो विधित्वे सम्भवति, विधित्वं सम्भवति चेदपि गोदोहनादिवत् भवति। गोदोहनादिवत् भवति इति चेत् विकल्पः, विकल्पः इति चेत् भवितुमपि अर्हति, न भवितुमपि अर्हति। गोदोहनं कर्मस्य अङ्गरूपेण कर्तव्यं, कर्मणः अङ्गरूपेण कर्तव्यं। तद् गोदोहनमित्याकारकम् एकं कर्माङ्गभूतम् अङ्गकर्म। तत् किमर्थं? शुद्धस्य उत्तमस्य तत्कालीनस्य क्षीरस्य प्राप्त्यर्थं। गोक्षीरं तत्र प्राप्तं भवेत्। तत् गोदोहनविद्यापि प्राप्तुं शक्यते। तद्विधिं विहाय अन्येन गोशालादिभ्यः समानीत क्षीरेणापि साधयितुं शक्यते। अतः तदानीं विकल्पो भवति। अतः स्पष्टयन्ति, यदि एषा विधिः तदानीं गोदोहनादिवद् भवति, नाम विकल्परूपो भवति। अतः अस्य विधित्वमेव न सम्भवति। विधिः इति चेत् कर्तव्यमेव इति स्यात्। रसानां रसतमत्वेन रूपेण अनुसन्धानं कृत्वापि उद्गीतस्य उपासनं कर्तुं शक्नोति। रसानां रसतमत्वेन अनुसन्धानं विनापि उद्गीतस्य सार्धत्रिमात्रकस्य प्रणवस्य उपासनं कर्तुं शक्नोति। अतः यदि इदं विधिरूपम् इति स्यात् तदानीं विकल्परूपं भवति, गोदोहनादिवद् भवति। अतः इदं विधिरूपं न विकल्पो भवति चेत् सः विधिर्न भवति। विधिः इति चेत् विधिः विधानं कर्तव्यं कर्तव्यमेव इति खलु भवेत्। अतः इदं विधिरूपं न विकल्परूपेण भवति इति कृत्वा, गोदोहनादिवद् भवति इति कृत्वा एतत् विधिरूपं न भवति। अतः एतत् दृष्टिविधिरूपं न भवितुमर्हति। अतः स्तुतिमात्रं, नाम उद्गीतस्य माहात्म्य उपवर्णनार्थं स्तुतिं करोति।
रसानां रसतमोऽयमुद्गीतः परमः पराध्यः अयमुद्गीतः इत्येवं रूपेण उद्गीतस्य स्तुतिमात्रमिदम् अर्थवादमात्रम् अर्थवादेन किं भवति चेत् तस्य माहात्म्यज्ञानं भवति अयं रसातां रसतमः एवञ्च परमः परार्थ्यः अतः अस्य उपासनं यद्वर्तते तत्र वयं प्रवृत्ताः भवामः नाम तदुपासनप्रवृत्तौ अतिशायितं प्रयत्नम् अस्मत्परस्तात् तत् स्तुतिरूपेण विद्यमानं कारयति माहात्म्यज्ञानं भवति चेत् वयं तत्र प्रवृत्ताः भवामः खलु ओहो अनेन एतादृशपुरुषार्थावाप्तिः भवति अतः एतस्य उपासनं वयं कुर्मः सार्धत्रिमात्रकस्य उद्गीतस्य उपासनं वयं कुर्मः इत्येवं रूपेण विचिन्त्य प्रवृत्ताः भवामः अतः स्तुत्या स्तोत्रेण तद्गतमाहात्म्यप्रतिपादनेन शीघ्रप्रवृत्तिः भवति अतः तदर्थम् एवं रूपेण माहात्म्य उपवर्णनं कृतम् उद्गीतस्य अतः इदं स्तुतिमात्रमेव विधिरूपमेव न इति पूर्वपक्षिणामाशयः इयमेव जुहुयात् स्वर्गलोके स्वर्गलोकः आहवनीयः इति कर्माङ्गभूतो उद्गीतादिसम्बन्धितया उपादानात् तत्स्तुतिमात्रमेव इयमेव जुहुयात् स्वर्गलोके आहवनीयः इतिवत् आहवनीयः यत् आहवनीयाग्निः तद्वत् इति दृष्टान्तः सः कर्माङ्गभूत उद्गीतं तत्सम्बन्धित्वेन रूपेण रसतमत्वस्य उपपादनं यथा स्वर्गलोकस्य कृते स्वर्गप्राप्तिरूपफलावाप्तौ आहवनीयः जुहुयादित्येवं रूपेण उच्यते नाम आहवनीयाग्नौ अग्नित्रयं तत्र आहवनीयाग्निः तत्र होमः कार्यः इत्येवं रूपेण उच्यते तद्वत् उपादानात् नाम स्वर्गप्रापक ज्योतिष्टोमादियज्ञसम्बन्धित्वेन रूपेण उपपादनम् एवम् उद्गीतविद्या उद्गीतस्य उपासनं तत्सम्बन्धित्वेन रूपेण रसानां रसतमत्व उपपादनं परमः परार्थ्यत्वरूपेण तस्य उपपादनम् अतः सम्बन्धित्वेन रूपेण उपादानात् एतत् स्तुतिमात्रमेव कथम् इति चेत् इयमेव जुहुयात् स्वर्गलोकः आहवनीयः इतिवत् यथा आहवनीयाग्नौ होमकरणे होमविधानं मिथ्याकारकं तत्सम्बन्धित्वेन रूपेण स्वीक्रियते तद्वत् उद्गीतसम्बन्धित्वेन रूपेण रसानां रसतमत्वस्य उपपादनात् तत् स्तुतिमात्रमेव न रसतमत्वादिकं दृष्टिविधिः नाम रसतमत्वदृष्ट्या उद्गीतस्य उपासनं कुर्वीत इति तु न विधि एव न अर्थवादरूपमेव इदम् इति प्रबलः पूर्वः पक्षः तदानीम् उपवर्णयति इति चेत् न अपूर्वत्वात् विधेः स्वरूपं किम् अप्राप्तस्य प्रापको विधिः अप्राप्तस्य प्रापकः विधिः भवति पूर्वं न प्राप्तः भवेत् पूर्वं न प्राप्तः स एव अपूर्वः न पूर्वः अपूर्वः अपूर्वत्वात् पूर्वम् अप्राप्तत्वात् इदमिदानीमेव तस्य विधानात् इदमिदानीमेव अत्र अप्राप्तस्य उपपादनात् सा विधिः भवति किं
रसानां रसतमत्वं न प्राप्तं पूर्वं कुत्रापि परमः परार्थ्यत्वमपि कुत्रापि पूर्वं न उपपादितम् अप्राप्तस्य इदानीं प्रापणं कृत्वा परमः परार्थत्वेन रूपेण रसानां रसतमत्वेन रूपेण उद्गीतस्य उपासनं कुर्वीत इत्यर्थः। अप्राप्तस्य प्राप्तिर्भवति चेत् तत् विधिरेव। अप्राप्तस्य प्राप्तस्यैव प्राप्तिर्भवति चेत् अनुवादः। अत्र अनुवादोऽपि न, अप्राप्तस्यैव प्राप्तिः अतः विधिः। रसानां रसतमत्वेन उद्गीतस्य विधानुसन्धानम् इति चेत् तत् कथम् इति चेत् उद्गीतस्य रसानां रसतमत्वदृष्ट्या उपासनं कुर्वीत। उद्गीतस्य परमः परार्थ्यत्वदृष्ट्या उपासनं कुर्वीत इति परमः परार्थ्यत्वदृष्टिः रसानां रसतमत्वदृष्टिः अत्र विधीयते। सत्यं खलु? प्रणवः ओङ्कारः सार्धत्रिमात्रकः अकारोकारमकारसहितनादात्मकः अयं प्रणवः वेदानाञ्च सर्वेषाञ्च मूलस्वरूपरूपेण विद्यमानः साक्षात् परमपुरुषस्य वाचकः। प्रणवस्यैव विस्तारः अष्टाक्षरी, प्रणवस्यैव विस्तारः द्वयमन्त्रः, प्रणवस्यैव अस्य विस्तारः चरमश्लोकः, प्रणवस्यैव अस्य विस्तारः सम्पूर्णः वेदराशिः, प्रणवस्यैव अस्य विस्तारः समस्त अध्यात्मसाहित्यप्रपञ्चः, प्रणवस्यैव अस्य विस्तारः सर्वोऽपि मन्त्रराशिः योऽयम् इदानीं समुपलभ्यमानः वेदमूलः वर्तते सः सर्वोऽपि प्रणवस्यैव विस्तारः। अतः प्रणवः इति चेत् साक्षात् परमपुरुषः परं ब्रह्मैव। नाम प्रणवोपासनमिति चेत् परं ब्रह्मोपासनं, परब्रह्मोपासनं मिथ्याकारकं, परमपुरुषस्य उपासनं मिथ्याकारकम् उद्गीतविद्यायाम् उपपाद्यते। तत्र परमः परार्थत्वदृष्ट्या उपासनं कुर्वीत, रसानां रसतमत्वदृष्ट्या उपासनं कुर्वीत इति दृष्टिविधानमेव उच्यते। अतः स्पष्टयन्ति राद्धान्तस्तु जुह्वादिविधिवत् उद्गीतादिविधेः अत्र असन्निधानात् रसतमत्वादेः अप्राप्तत्वाच्च उपासीता इति विधिप्रत्ययेन च न स्तुतिमात्रं दृष्टिविधिरेव उपपादयन्ति सिद्धान्तिनः। न स्तुतिर्नास्ति इति न वदामः, स्तुतिरस्ति। स्तुतिः नाम स्तोत्रं, स्तोत्रं च गुणिनिष्ठगुणाभिधानं, गुणिनि विद्यमानस्य गुणस्य अभिधानम्। अत्र गुणी प्रणवः ओङ्कारः नादसहितः अक्षरत्रयात्मकः एषः, तस्य गुण अभिधानं करोति। रसानां रसतमोऽयं परमः परार्थ्यः। स्तुतिरस्ति, स्तुतिमात्रमेव इति न वदन्ति। एतत् न स्तुतिमात्रं, स्तुत्या सह तस्य उद्गीतस्य रसानां रसतमत्वदृष्ट्या उपासीता उपासनं कुर्वीता इति विधानं करोति। परमः परार्थ्यत्वदृष्ट्या तस्य उद्गीतस्य उपासनं कुर्वीता इति विधानं करोति। उपासीता
उपासीता इति विधिवाक्यं वर्तते, अन्वयो भवति, अतः इदं विधिवाक्यं विधिरूपम्। एवञ्च रसानां रसतमत्वम् अस्य प्रणवस्य पूर्वं कुत्रापि न प्राप्तं। परमः परार्थ्यत्वं पूर्वं कुत्रापि न प्राप्तम्, अप्राप्तस्य प्रापकः विधिः। अतः इदं विधिरूपमेव। परन्तु उद्गीतमुपासीता इति उद्गीतस्य विधिरस्ति खलु, उपासनं विहितं खलु इति चेत् तस्य अङ्गोपासनमिदं। नाम उद्गीतस्य रसानां रसतमत्वदृष्ट्या उपासीता, उद्गीतस्य उद्गीतमिदं परमः परार्थ्यत्वदृष्ट्या उपासीता इति दृष्टिविधानमेव इदं, न स्तुतिमात्रं, दृष्टिविधिरेव। कुतः? रसतमत्वादेः अप्राप्तत्वात्। उद्गीतविधेः अत्र असन्निधानात् जुह्वादिविधिवत् इति एकः दृष्टान्तः। पर्णमयी जुहुर्भवति इति भवति खलु। पर्णमयित्वदृष्ट्या एव तत्र जुह्वोः ग्रहणं कर्तव्यं। पर्णमयत्वं नास्ति चेत् लोहमयत्वादिना तस्य ग्रहणं न कर्तव्यम्। अतः जुह्वादिवत् अस्य अपि दृष्टिविधित्वमेव, विधित्वमेव, स्तुतिमात्रत्वं नास्ति इति उद्गीतस्य कर्माङ्गाश्रयाणाञ्च एतेषां दृष्टिविशेषाणां विधिः एव आस्थेयः, स्तुतिमात्रत्वं न आश्रयणीयम् इत्यभिप्रायेण भगवान् बादरायणः अस्मत्कृते स्पष्टप्रतिपत्तिं कारयति। स्तुतिमात्रमुपादानादिति चेन्नापूर्वत्वात् भावशब्दाच्च इति। स्तुतिमात्राधिकरणं तदग्रे तृतीयम् अधिकरणं पारिप्लवार्थाधिकरणम्। तदादौ अस्यापि अधिकरणस्य पारायणं। पारिप्लवार्था इति चेत् न विशेषितत्वात् तथा चैकवाक्योपबन्धात् इति सूत्रद्वयात्मकम् इदमपि अधिकरणं। सहैव द्वयोः अपि सूत्रयोः व्याख्यानं। प्रतर्दनो ह वै दैवोदासिः इत्यादयो वेदान्तेषु आख्यानविशेषाः किं परिप्लवप्रयोगार्था उत तत्र विद्याविशेषितप्रतिपादिना विशेषप्रतिपादनार्था इति संशयः। आख्यानानि शंसन्ति इति परिप्लवे विनियोगात् तदर्थाः इति पूर्वः पक्षः। राद्धान्तस्तु आख्यानानि शंसन्ति इत्युक्त्वा मनुर्वैवस्वतो राजा इति मन्वाद्याख्याने विनियोगस्य विशेषितत्वात् तं माम् आयुरमृतमित्युपास्वा आत्मा वा अरेः द्रष्टव्यः इत्यादि विधिना एकवाक्यत्वाच्च सोरोदीत् इत्यादिवत् विद्या विध्यर्था एव सूत्रद्वयमपि व्याख्यातम्।